भगवति हेशिति काण्डकुटुम्बिनि भूरि कुटुम्बिनि भूरि कृते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते सुरवर वर्षिणि दुर्धर दर्शिनि दुर्मुखवर्षिणि हर्षरते त्रिभुवन पोषिणि शङ्कर दोषिणि कल्मषमोषिणि घोषरते मुदनुरनिरोषिणि दुर्मदशोषिणि दुर्मदमोषिणि सेतुसुते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते महिषासुरमर्दिनि रम्यकपर्दिनि वराय नमः पादयोः पाद्यं हस्तयोः अर्घ्यं मुखकमले आचमनीयं सर्वाङ्गे स्नानीयं जलं समर्पयामि गन्धम् अक्षतान् पुष्पं समर्पयामि नमस्कार करेवना वराय नमः नमस्कारान् समर्पयामि लक्ष्मी रूपिणी कन्यां पूजये વિષ્ણુ રૂપી વરરાજાને લક્ષ્મી રૂપિણી કન્યાનું આજે દાન થઈ રહ્યું છે એટલે કન્યાનું પૂજન એ લક્ષ્મી સ્વરૂપા છે માં ભગવતી સ્વરૂપા છે એ મારી એમના પાદ પ્રક્ષાલનની વિધિ કરીએ ઓમ શ્રી શ્ચલે લક્ષ્મી શાવન્યા બહોરાત્રે આશ્વે નક્ષતરા ધીરો વામશ્વિનો વ્યાધ્રમા सरस्वती माभिया त्रिशतोदशाः सरस्वती तो पञ्चदाशो देशे भवत्सरिता भूर्भुवस्वः श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद ॐ श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः पादयोः पाद्यं हस्तयोः अर्घ्यं मुखकमले आचमनीयं सर्वाङ्गे स्नानीयं जलं समर्पयामि गन्धम् अक्षतान् समर्पयामि उत्थाय लक्ष्मीरूपिणी कन्यां पूजयेत सरसिजनिलये सरोजहस्ते धवलतरां सुगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसिद्धमह्य सरसिजनिलये सरोजहस्ते धवलतरां सुगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसिद्धमह्य शोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः नमस्ते तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोस्तुते नमस्ते गरुडारूढे कोलासुरभयङ्करे सर्वभवदेवी महालक्ष्मी नमोस्तुते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोस्तुते सिद्धिबुद्धिप्रदे देवी बुद्धिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी
शक्ति महेश्वरी योग जे योग संभोजे महालक्ष्मी नमोस्तुते भगवत्यै महालक्ष्म्यै नमः नमस्कार